श्रीमद्भगवद्गीतायां बहु किमपि अस्ति, वयं वदामः, शृण्मः अपि, परं तत्र लाभः तदैव यदा वयं तद् पठेम। प्रतिदिनम् अस्माकं कश्चन संस्कारः भवेत्, संस्कारः स्यात् यत् मया प्रतिदिनं किमपि एकं श्लोकं वा एकः अध्यायः वा इति पठनीयः। तदर्थम् अस्माभिः एका योजना स्वीकर्तव्या। प्रतिवर्षमपि गीता जयन्ती इति वयं शृणुमः। कार्यक्रमः अपि संस्कृतभारती द्वारा अपि आयोज्यते, अन्या भिन्न संस्थाः अपि आयोजनं कुर्वन्ति। गीता जयन्ती एषः कार्यक्रमः, एषः अवसरः मार्गशीर्ष शुक्ल एकादश्यां। तस्मिन्नेव दिवसे श्रीकृष्णः अर्जुनम् उद्दिश्य गीताम् उपदिष्टवान्। तद्दिने सम्पूर्णे अपि देशे एतस्य यः भवति शिक्षाशास्त्रीकक्षायां भवन्तः बहवः अपि जानन्ति, मध्ये अवधाने एव व्यवधानम् इति कश्चन जातः, तो पुनः आगच्छन्तु अत्रैव गीता जयन्ती मार्गशीर्ष शुक्ल एकादशी। अस्मिन् वर्षे प्रायः डिसेम्बर् मासस्य 6 दिनाङ्के मार्गशीर्ष शुक्ल एकादशी। तद्दिने अस्माभिः सर्वैरपि स्वस्वस्थाने, स्वग्रामे वा, स्वविद्यालये वा, स्वमहाविद्यालये वा अथवा संस्कृतभारती द्वारा यत्र कार्यक्रमः तत्र सर्वैरपि श्रीमद्भगवद्गीतायाः पाठः करणीयः। तदर्थमेव, यतोहि गीतायां बहु किमपि अस्ति, वयं सर्वे जानीमः एव, परं तत्र स्वयं अस्माकं यावत्पर्यन्तम् अध्ययनं तस्य पाठः न भवति तावत्पर्यन्तं तद्विषये अस्माकं किं किम् अस्ति, कथम् अस्ति, तावत्पर्यन्तं ज्ञानं न भवति। विश्वे अद्य वयं पश्यामः विश्वबन्धुत्वस्य अभावः, यूनिवर्सल ब्रदरहुड यदस्ति तस्य अभावः दृश्यते। तस्मात् कारणात् सर्वत्र अशान्तिः। सः विश्वबन्धुत्वस्य अभावः गीता पठनेन सः अभावः न भवति, पुनः सर्वत्र विश्वबन्धुत्वस्य भावः भवति।